विभूतिपाद देशबन्धः चित्तस्य धारणा तत्र प्रत्येकतानता ध्यानं तदेव अर्थमात्रनिर्भासः स्वरूपशून्यमेव समाधिः त्रयमेकत्र संयमः तज्जयत् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थाननिरोधसंस्कारयोः अविभवप्रादुर्भावो निरोधक्षणचित्तान्वयः निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थट एकाग्रतयोः क्षयोदयो चित्तस्य समाधिपरिणामः ततः पुनः शान्तुदितौ तुल्यप्रत्ययौ चित्तस्य एकाग्रतपरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामाः व्याख्याताः शान्तोदितव्यपदेस्य धर्मानुपाति धर्मी क्रमण्यत्वं परिणामन्यत्वे हेतुः परिणामत्रयसंयमात् अतीत अनागतज्ञानं शब्दार्थप्रत्ययानाम् इतरेतराध्यासात् संकरः तत्प्रविभागसंयमात् सर्वभूतऋतज्ञानं संस्कारसाक्षात्करणात् पूर्वजातिज्ञानं प्रत्ययस्य परचित्तज्ञानं नाच तत्सालम्बनं तस्य आविषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुप्रकाशासंप्रयोगे अन्तर्धानम् एतेन शब्दादि अन्तर्धानम् उक्तं सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरान्तज्ञानम् अरिष्टेभ्यः वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्तालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानं भुवनज्ञानं सूर्यसंयमात् चन्द्रे तारव्यूहज्ञानं ध्रुवे तद्गतिज्ञानं नाभिचक्रे कायव्यूहज्ञानं कण्ठकूपे क्षुत्पिपासा निवृत्तिः कूर्मनाड्यां स्थैर्यं मूर्धज्योतिषि सिद्धदर्शनं प्रतिभात् वा सर्वं हृदये चित्तसंवित् सत्त्वपुरुषयोः अत्यन्तसंकीर्णयोः प्रत्यय अविशेषः भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानं ततः प्रातिभा श्रवण वेदन आदर्श आस्वादवार्ताः जायन्ते ते समादौ उपसर्गाः व्युत्थाने सिद्धयः मन्दकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उडानजयात् जलपङ्ककण्टकादिषु असङ्गः उत्क्रान्तिः च समानजयात् ज्वलनं श्रोत्र आकाशयोः सम्बन्धसंयमात् दिव्यं श्रोत्रं काय आकाशयोः सम्बन्धसंयमात् लघुतुला समापत्तेः च आकाशगमनं मही अकल्पिता वृत्तिः महाविदेह ततः प्रकाशावरणक्षयः स्थूल स्वरूप सूक्ष्म अन्वयार्थवत्व संयमात् भूतजयः ततः अनिमादि प्रादुर्भावः काय संपत् तधर्म अनभिघातः च रूपलावण्य बलवज्र संहननत्वानि काय संपत् ग्रहण स्वरूप अस्मित अन्वय अर्थवत्व संयमात् इंद्रियजयः ततः मनोजवित्वं विकरणभावः प्रधानजयः च सत्वपुरुष अन्यता ख्यातिमात्रस्य सर्वभाव अधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यात् अपि दोषबीजक्षये कैवल्यं स्थान्युपनिमन्त्रणे संगस्मयाकरणं पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानं जातिलक्षणदेशैः अन्यता अनवच्छेदात् तुल्ययोः ततः प्रतिपत्तिः तारकं सर्वज्ञानं सर्वता ज्ञानम् आक्रमं च इति विवेकजं ज्ञानं सत्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् इति।